अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। न भवति न भवति मध्ये मध्ये बहु अवरोधः भवति किं करणीयं मध्ये समस्या दृश्यते किमपि श्रूयते वा दृश्यते वा आम् आं महोदय अस्तु पश्यामः इदानीं प्रयत्नं कुर्मः तर्हि तत्र वयं ह्यः सायङ्काले तु तत्र 82तमकारिकां वयं दृष्टवन्तः 82तमकारिका तदनन्तरं पुनः इदानीं 83तमकारिका तत्र अस्माभिः द्रष्टव्या अस्ति 83 कारण यथानुवाक श्लोको वा सोढत्वम् उपगच्छति आवृत्त्या न तु सग्रन्थ प्रत्यावृत्ति निरूप्यते इति वयं ह्यः दृष्टवन्तः तत्र अस्माभिः एतद् उक्तं तत्र प्रत्यावृत्ति कियत् ज्ञातम् इति वयं न पश्यामः तत्र केवलं प्रत्यावृत्ति विषये अस्माभिः चिन्तनं न करणीयं तत्र आहत्य यत् ज्ञानं भवति तदेव तत्र दृश्यते इति ह्यः तस्मिन् विषये तर्हि तद् दृष्टान्तम् उक्तं तत्र यथानुवाकश्लोको वा इति दृष्टान्तः तं दृष्टान्तम् उक्त्वा तदनन्तरं पुनः तस्य दार्ष्टान्तिकं विवरणं कर्तुं प्रयतते तत्र दार्ष्टान्तिकं तस्य विवरणं कर्तुम् आरम्भं करोति तत्र एवमस्ति आवृत्ति तु न निरूप्यते इति उक्तम् अर्थात् प्रत्येकम् आवृत्तिमध्ये कियत् अध्ययनं जातं कियत् कण्ठस्थीकरणं जातम् इति तु न पश्यति तथा तु नास्ति तर्हि तदेव स्वीकृत्य पुनः दार्ष्टान्तिकं प्रतिपादयति अस्माकं विषयः पुनस्मारणाय अस्माकं विषयः चलति तदपि अहम् एकवारं पुनः स्मारयामि 81 तः 84 पर्यन्तं ध्वनि तस्य अभिव्यक्तौ मतत्रयम् इति विषयः आसीत् तर्हि तत्र 83 इति 83 84 इतोपि कारिकाद्वयम् अस्मिन्नेव विषये प्रतिपादयति ध्वनेः अभिव्यक्तौ मतत्रयम् तर्हि तत्र प्रथमं 80 मध्ये तत्र तदा तत्र त्रिमतम् 81 80 मध्ये वयं स्मरामः 80 कारिकां वयं स्मरामः तत्र मतत्रयम् उपपादितं स्फोटरूपाविभागेन ध्वनेः ग्रहणमिष्यते तदनन्तरं कश्चित् ध्वनिः असंवेद्यः इति अन्यैः स्वतन्त्रः प्रकल्पितः इति 81 82 यथानुवाकश्लोको वा सोढत्वम् उपगच्छति आवृत्त्या न तु सग्रन्थ प्रत्यावृत्ति निरूप्यते इति उक्तं तत्र
दृष्टान्तम् उक्तं। तदनन्तरम् इदानीं दार्ष्टान्तिकं प्रतिपादयति। प्रत्ययैरनुपाख्येयं पठामि, भवन्तः अपि अनुवदन्तु। प्रत्ययैरनुपाख्येयै प्रत्ययै अनुपाख्यै गुणैस्तथा ग्रहणानुगुणैस्तथा ध्वनिप्रकाशिते शब्दे ध्वनिप्रकाशिते शब्दे स्वरूपमवधार्यते। स्वरूपमवधार्यते। पुनरेकवारं प्रत्ययैरनुपाख्येयै प्रत्ययैरनुपाख्यै ग्रहणानुगुणैस्तथा ग्रहणानुगुणैस्तथा ध्वनिप्रकाशिते शब्दे स्वरूपमवधार्यते। स्वरूपमवधार्यते। प्रत्ययैः बहु विलम्बेन आयाति कस्यचित् ध्वनिः। प्रत्ययैः अनुपाख्ये तथा ध्वनिप्रकाशिते शब्दे स्वरूपम् अवधार्यते इति पदच्छेदः। प्रत्ययैः अनुपाख्येयैः ग्रहणानुगुणैः तथा ध्वनिप्रकाशिते शब्दे स्वरूपम् अवधार्यते इति अनुपाख्यैः इति शब्दस्य एवम् अर्थः भवति। एषः ध्वनिः स्फोटं स्पष्टतया भासयति इति वक्तुं न शक्यते। तदेव तदा उपाख्येयः न अनुपाख्यैः इति उक्तम्। अनुपाख्यैः इत्युक्ते वयम् एकं पूर्णं वाक्यं पश्यामः। एकं वाक्यं पश्यामः चेत् तत्र वयम् एतद् वक्तुं न शक्नुमः, एषः ध्वनिः एतस्य पूर्ण अर्थबोधः कारितः। तत्र क्रमशः ध्वनिः भवति। तर्हि वयं यदा वयं यथानुवाकश्लोको वा इत्यत्र वयं वक्तुं शक्नुमः वा? भवन्तः प्रथमवारं पठितवन्तः, द्वितीयवारं पठितवन्तः, तृतीयवारं पठितवन्तः, तदा वक्तुं न शक्यते कस्मिन् समये पूर्णं कण्ठस्थीकरणं जातं। तर्हि वक्तुं न शक्नुमः वयम्। एवमेवं ध्वनिः अपि एवमस्ति। एषः ध्वनिः एतस्य अर्थावबोधस्य कारणम् इति वक्तुं न शक्यते। समूहः अस्ति तत्र, कश्चन समूहः तत्र, तदेव अनुपाख्येयः अस्ति। प्रत्येकं स्फुटं स्फोट अप्रकाशतया इदं तदित्यव्यपदेशैः इति तत्र विवरणं दत्तं। पश्यतु, प्रत्येकं स्फुटं स्फोट अप्रकाशतया, अर्थात् एकैकध्वनिः वयम् एवं वक्तुं न शक्नुमः एतेन स्फोटः स्फोटः अभिव्यक्तः इति, तथा वक्तुं न शक्यते। पूर्णं यदा रामः वनं गच्छति, रामः वनं गच्छति इति तत्र कस्य ध्वनेः उच्चारणसमये अस्माकं पूर्णबोधः जातः इति वक्तुं वयं न शक्नुमः। तदा अनुपाख्येयमस्ति, न उपाख्येयम्, अनुपाख्येयं। तथा उपाख्यानं कर्तुं वयं न शक्नुमः इति। तर्हि अनुपाख्येयैः एते ध्वनयः अनुपाख्येयाः। एते ध्वनयः अनुपाख्येयाः। एते ध्वनयः, एतेभ्यः ध्वनिभ्यः वयम् एतद् वक्तुं न शक्नुमः कस्य ध्वनेः उच्चारणानन्तरम् अर्थावबोधः जातः, शब्दावबोधः जातः इति। परन्तु अनुपाख्यैः तथापि ग्रहणानुगुणैः ग्रहणाय एतद् आवश्यकमस्ति। अर्थात् अनुपाख्येयाः भवन्ति ध्वनयः, परन्तु तथापि ग्रहणानुगुणाः अपि भवन्ति। अर्थात् स्फोटस्य ग्रहणाय अनुगुणाः भवन्ति एते ध्वनयः।
एतैः विना ध्वनिभिः विना स्फोटस्य ग्रहणं तु न भवति। तेन कारणेन एते कीदृशाः ग्रहणानुगुणाः भवन्ति। तर्हि ग्रहणानुगुणैः इति अर्थात् अन्त्यध्वनिजन्य तत्र किमस्ति अन्त्यध्वनिजन्य व्यक्तस्फोटग्रहणोन्मुखैः प्रत्ययैः पूर्वपूर्वध्वनिजनितबुद्धिभिः सह ध्वनिप्रकाशिते शब्दे स्वरूपम् अवधार्यते इति अस्ति। कथं भवति इत्युक्ते तत्र सरला प्रक्रिया। तत्र कथमस्ति अन्त्यध्वनिजन्य व्यक्तस्फोटग्रहणोन्मुखैः अर्थात् अंतिम ध्वनिजन्य व्यक्तस्फोटग्रहणोन्मुखैः प्रत्ययैः प्रत्ययैः नाम प्रत्यय नाम पूर्वपूर्व ध्वनिजनित बुद्धिभिः इति। तत्र रामः वनं गच्छति ति तकारोत्तर इकारः श्रुतः सः अन्त्यध्वनिः तदनन्तरं पूर्वपूर्वध्वनिः अस्ति रामः वनं गच्छति इति पूर्वपूर्वध्वनिः अस्ति। तर्हि अन्तिमध्वनिः अन्त्यध्वनि व्यक्त स्फोटग्रहणोन्मुखैः अर्थात् अन्तिम ध्वनेः श्रवणानन्तरं पूर्ण अर्थावगमनाय प्रत्ययैः ते प्रत्ययाः भवन्ति। प्रत्ययैः इत्युक्ते पूर्वपूर्वध्वनिजनित बुद्धिभिः सह इति। तर्हि अनुपाख्यैः तथापि ग्रहणानुगुणैः पूर्वोच्चारितध्वनीनां प्रत्ययैः सह तत् पूर्वोच्चारितध्वनीनाम् इति अत्र नास्ति तदस्माभिः योजनीयम् अन्वये। कथमन्वयः भवति अनुपाख्यैः पुनः तदनन्तरं कंसे तथापि इति अत्र श्लोके नास्ति परन्तु अस्माभिः योजनीयं। तथापि ग्रहणानुगुणैः तदनन्तरम् एकं वाक्यं योजनीयं पूर्वोच्चारितध्वनीनां तदत्र नास्ति पूर्वोच्चारितध्वनीनां प्रत्ययैः सह अर्थात् पूर्व उच्चारितध्वनीनां ज्ञानेन सह बुद्धिभिः सह। ध्वनिप्रकाशिते शब्दे इति अग्रिमं पदम्। ध्वनिप्रकाशिते शब्दे तर्हि ध्वनिप्रकाशिते शब्दे इत्युक्ते किम् अन्त्य इति तत्र योजनीयम्। अन्त्यध्वनिप्रकाशिते शब्दे अर्थात् अन्त्यध्वनिद्वारा प्रकाशिते शब्दे स्वरूपम् अवधार्यते। कस्य स्वरूपम् अवधार्यते स्फोटस्वरूपम् अवधार्यते। स्फोट इति तत्र योजनीयम्। स्फोटस्वरूपम् अवधार्यते। अत्र अन्वयकरणाय किञ्चित् कठिनता अस्ति। अन्वयकरणाय बहूनां शब्दानाम् अध्याहारः करणीयः भवति तदा अर्थः स्पष्टः भवति अन्यथा स्पष्टता न भवति। पश्यतु इदानीम् एकवारं पुनरेकवारं वयं पश्यामः। अनुपाख्यैः इत्युक्ते वयं वक्तुं न शक्नुमः एषः ध्वनिः स्फोटस्य स्पष्ट अवभासने कारणम् इति वक्तुं न शक्यते तादृश अनुपाख्यैः। तथापि तर्हि एवं प्रयोजनं कस्य अस्ति इति वक्तुं न शक्नुमः। तथापि ग्रहणानुगुणैः नाम स्फोटस्य ग्रहणाय सहायकैः। पुनः प्रत्ययैः इत्यस्य पूर्वमस्ति पूर्वोच्चारितध्वनीनां प्रत्ययैः सह इत्यपि नास्ति सह इति योजनीयम्। पूर्वोच्चारितध्वनीनां प्रत्ययैः सह पूर्वोच्चारितध्वनीनां पूर्वम् उच्चारितस्य ध्वनेः बुद्धि ज्ञानेन सह अन्त्यध्वनिप्रकाशिते शब्दे। अन्त्यध्वनि तत्र ध्वनिप्रकाशिते इति श्लोके अस्ति
परन्तु अस्माभिः अन्त्यशब्दस्य अपि योजनं करणीयं तत्र। तर्हि अन्त्यध्वनिप्रकाशिते शब्दे अन्त्यध्वनिप्रकाशिते शब्दे अर्थात् अन्त्यध्वनिद्वारा प्रकाशिते शब्दे किं स्फोटस्वरूपम् अवधार्यते। स्फोटस्वरूपं स्फोट इति तत्र नास्ति, अत्र केवलं श्लोके स्वरूपम् अवधार्यते इति अस्ति। तत्र कस्य स्वरूपम् अवधार्यते इति अस्माभिः वक्तव्यं भवति। कस्य स्वरूपम् अवधार्यते? स्फोटस्य स्वरूपग्रहणं भवति। अवधार्यते इति ग्रहणं भवति इत्यर्थः। स्फुटः भवति इत्यर्थः। निश्चीयते इत्यर्थः। अवधार्यते किं निश्चीयते? स्वरूपम् निश्चीयते। स्वं रूपं स्वाभाविकं रूपं स्वरूपं नाम स्वाभाविकं रूपम् अक्रमस्फोटस्वरूपम् अवधार्यते निश्चीयते। तदेव तत्र स्वरूपं नाम स्फोटस्वरूपम् इति वक्तव्यम् अस्माभिः। स्फोटस्वरूपम् अवधार्यते। तर्हि पश्यतु तस्य अवधारणक्रमः यदा यथानुवागश्लोको वा सोढत्वम् उपगच्छति इत्यत्र वयं कथं उक्तवन्तः? यदि यः कोऽपि वा भवतु 15 वारं एकः श्लोकं पठति, तदनन्तरं 15 वार पठनानन्तरं तस्य श्लोकः कण्ठस्थीकृतः भवति। तर्हि 15 वारम् अन्तिमवारं यदा सः पठति 15, तर्हि पूर्व उच्चारितस्य सहायेन अन्तिम उच्चारणेन तस्य श्लोकस्य कण्ठस्थीकरणं भवति इति प्रक्रिया। अर्थात् प्रथमवारतः आरभ्य 15 वारपर्यन्तं यत् कृतं तस्य बुद्धि तस्य सहायेन किं भवति? 15तम अन्तिमवार पठनेन श्लोकः कण्ठस्थीकृतः भवति। एवमेव ध्वनेः विषये अपि एवमस्ति। अन्तिमध्वनिना पूर्णस्फोटस्य अवबोधः भवति, परन्तु अन्तिमध्वनिना अवबोधनकाले पूर्व उच्चारितध्वनीनां सहायः भवति, अनुगुणत्वं भवति, सहायकत्वं भवति। तेन सहायकत्वेन अन्तिमध्वनिना यद् उच्चारितः भवति तेन शब्दः स्फुटः भवति, अर्थः निश्चितः भवति इति आशयः। इति दृष्टान्तेन सह एतस्य समन्वयः कृतः। एवं तस्य समन्वयः। एकवारम् अन्वयम् उक्त्वा अग्रे गच्छामः। अवगतमिति मन्ये, अर्थः स्पष्टः जातः। पूर्वतनश्लोकेन सह एतस्य कनेक्षन् करणीयं। यथानुवाकश्लोको वा इति दृष्टान्तम्, एतत् तस्य दार्ष्टान्तिकं। तदेव दार्ष्टान्तिकमाह इति उक्तं तत्र। अनुपाख्यैः तथापि ग्रहणानुगुणैः पूर्वोच्चारितध्वनीनां प्रत्ययैः सह अन्त्यध्वनिप्रकाशिते शब्दे स्फोटस्वरूपम् अवधार्यते। स्फोटस्वरूपम् अवधार्यते इति श्लोकस्य अन्वयः। तत्र इदानीं तत्र स्पष्टता जाता इति मन्ये। तत्र सर्वत्र सर्वेषामपि ध्वनीनां कार्यकारित्वम् अस्ति इत्यर्थः। कार्यकारित्वम् अस्ति, तत्र कार्यकारित्वं विना तद् व्यर्थप्रयोगः नास्ति इति तस्य आशयः। अर्थात् पूर्वपूर्वम् उच्चारितध्वनीनां सहायेन अन्तिमसमये उच्चारितध्वनिना शब्दस्य प्रकाशकत्वं भवति इति पुनरपि तत्र दृष्टान्तम् उक्त्वा अग्रे पुनः तस्यैव पुनः इतोपि एका कारिका अस्ति, तस्मिन्नेव विषये पूर्वोक्तं शब्दस्वरूपावधारणं स्पष्टयति इति। एतं श्लोकं वयं पठामः, तदनन्तरम् अग्रे गच्छामः। प्रत्ययैरनुपाख्यैः ग्रहणानुगुणैस्तथा ध्वनि प्रकाशिते शब्दे स्वरूपमवधार्यते।
अग्रिमः श्लोकः पूर्वोक्तम् एतत् अन्तिमः श्लोकः अस्मिन् प्रकरणे पूर्वोक्तं शब्दस्वरूपावधारणं स्पष्टयति। तत्र अग्रिमश्लोकः अहं पठामि। नादैराहितबीजायाम् नादैराहितबीजायाम् अन्त्येन ध्वनिना सह अन्तेन ध्वनिना सह ध्वनिना सह आवृत्तपरिपाकायाम् आवृत्तपरिपाकायाम् बुद्धौ शब्दोऽवधार्यते। बुद्धौ शब्दो अवधार्यते। पुनरेकवारम्। नादैराहितबीजायाम् नादैराहितबीजायाम् अन्त्येन ध्वनिना सह अन्तेन ध्वनिना सह आवृत्तपरिपाकायाम् आवृत्तपरिपाकायाम् बुद्धौ शब्दोऽवधार्यते। बुद्धौ शब्दो अवधार्यते। नादैः आहितबीजायाम् अन्त्येन ध्वनिना सह आवृत्तपरिपाकायां बुद्धौ शब्दः अवधार्यते इति पदच्छेदः। नादैः आहितबीजायाम् अन्त्येन ध्वनिना सह आवृत्तपरिपाकायां बुद्धौ शब्दः अवधार्यते इति तत्र पदच्छेदः। तत्र नादः इत्युक्ते ध्वनिः इत्यर्थः। नादशब्दस्य ध्वनिः इत्यर्थः। नादैः नादैः इत्युक्ते पूर्वजन्यनादैः पूर्वपूर्वध्वनिभिः इत्यर्थः। पूर्वजन्यनादैः इत्युक्ते पूर्वपूर्वध्वनिभिः पूर्वजन्यनादैः सह सह इति नास्ति, सह इति योजनीयं, पूर्वजन्य नास्ति तदपि योजनीयं। पूर्वजन्य इति ब्राकेट्, पूर्वजन्यनादैः सह आहितबीजायाम् आहितं समर्पितं बीजं भावना यस्याम् इति तत्र अस्ति। अर्थात् अभिव्यक्तेः हेतुः इत्यर्थः। आहितबीजं नाम आहितं नाम समर्पितं बीजं भावना यस्यां सा तस्याम् आहितबीजायाम् इत्युक्ते अभिव्यक्ति हेतौ इत्यर्थः। अर्थात् अभिव्यक्तेः हेतु अर्थात् पूर्वजन्य नादैः सह आहितबीजायाम् आवृत्तपरिपाकायां बुद्धौ अन्त्येन ध्वनिना सह शब्दः अवधार्यते इति अन्वयः। शब्दः अवधार्यते अर्थात् उद्दिष्ट शब्दः शब्दस्य धारणा भवति। शब्दः अवधार्यते। शब्दः अवधार्यते इत्युक्ते शब्दः शब्दस्य अवगमनं भवति इत्यर्थः। शब्दस्य अवगमनं भवति। कथम् अवगमनं भवति? अन्त्येन ध्वनिना सह। अन्त्येन ध्वनिना सह शब्दस्य अवगमनं भवति। अन्त्येन ध्वनिना इत्युक्ते अन्तिमम् उच्चारितेन ध्वनिना सह। अर्थात् अन्तिमसमये यः ध्वनिः उच्चारितः, यदा रामः वनं गच्छति इत्यर्थे इत्यत्र इ अन्तिमध्वनिः इ, तर्हि अन्त्येन ध्वनिना सह शब्दः अवधार्यते। कथम् अवधार्यते? कुत्र अवधार्यते? बुद्धौ अवधार्यते। तर्हि बुद्धौ अन्त्येन ध्वनिना सह शब्दः अवधार्यते। बुद्धौ यः श्रोता तस्य बुद्धौ
अन्त्येन ध्वनिना सह, अन्तिमध्वनिना सह, अन्तिमध्वनिः यदा श्रूयते अन्तिमध्वनिना सह शब्दः अवधार्यते। कीदृशबुद्धौ अवधारणं भवति? आवृत्तपरिपाकायां बुद्धौ, आवृत्तपरिपाकायां बुद्धौ। आवृत्तः नाम आवर्तनेन ध्वनि संस्कृतः बुद्धि। यदा आवर्तनेन वारं वारं श्रवणेन आवर्तनेन ध्वनि संस्कारेण परिपाकः भवति बुद्धि। वारं वारं श्रुत्वा परिपाकः भवति। यत्र परिपाकः नास्ति तत्र तु अवगमनं न भवति। तर्हि आवृत्तपरिपाकायाम् इति उक्तम्। आवृत्तः अभ्यस्तः, आवृत्तः नाम अभ्यस्तः, परिपाकः यस्याः सः तस्याम् आवृत्तः, अर्थात् अवधारण विघ्नभूतस्य रागादिकषायस्य परिपाकः परिपाचनं यस्याम् इति तत्र विवरणे अस्ति। अर्थात् पूर्णरूपेण अवगमनस्य कृते कापि बाधा भवति, सा बाधा पूर्णरूपेण निर्गता। श्रुत्वा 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 भाषां श्रुत्वा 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 परिपाक बुद्धि भवति। यदि भाषां श्रुत्वा परिपाकः न भवति चेत् अवगमनं न भवति, अवगमनं न भवति। वयं पृच्छामः भवान् किम् उक्तवान्, भवान् किम् उक्तवान् इति वयं पृच्छामः। यत्र आवृत्तपरिपाकत्वं भवति तत्र एकवारं श्रवणेन अवगमनं भवति। अन्यथा किं भवति? यदा अहं 5 वारं वदामि चेदपि भवन्तः मां पृच्छेयुः, ए भवान् किम् उक्तवान्, भवान् किम् उक्तवान्, न अवगतं न अवगतम्। तस्य कारणं किमस्ति? तत्र आवृत्तपरिपाकता नास्ति। यत्र आवृत्तपरिपाकत्वं भवति बुद्धौ, बुद्धि कीदृशी बुद्धिः भवति? आवृत्तपरिपक्वा बुद्धि, आवृत्तपरिपक्वा बुद्धिः भवति। तदेव आवृत्तपरिपाकायां बुद्धौ इति, बुद्धौ इत्यस्य विशेषणमस्ति आवृत्तपरिपाकायाम्। आवृत्तपरिपाकायां बुद्धौ अन्त्येन ध्वनिना सह शब्दः अवधार्यते, शब्दः अवधार्यते। बुद्धेः अग्रिमम् एकं विशेषणमस्ति आहितबीजायाम्। आहितबीजायाम् अभिव्यक्तेः हेतु बुद्धिः अस्ति। अभिव्यक्तेः हेतुः बुद्धि, तादृशबुद्धौ इति। तर्हि किं किम् अभवत् इदानीं? पूर्वजन्य नादैः सह आहितबीजायाम् आवृत्तपरिपाकायां बुद्धौ। बुद्धौ इत्यस्य विशेषणद्वयं, बुद्धौ इत्यस्य विशेषणद्वयं किं किम्? आहितबीजायाम् इति एकं विशेषणं, द्वितीयं विशेषणम् आवृत्तपरिपाकायाम् इति द्वितीयं विशेषणं। तर्हि आहितबीजायाम् आवृत्तपरिपाकायां बुद्धौ अन्त्येन ध्वनिना सह शब्दः अवधार्यते। शब्दस्य धारणा भवति इत्यर्थः। यदा पश्यतु, एतस्य एकम् उदाहरणं वयं पश्यामः। वयम् एकफलस्य बीजं स्थापयामः। एकफलवृक्षस्य स्फोटज्ञानम् इति एकं फलम् इति चिन्तयतु। स्फोटज्ञानम् इति एकं फलम् इति चिन्तयतु। तत् कथं भवति? फलं कथं भवति? तस्य प्राप्तिः इति चिन्तयतु। एकफलस्य प्राप्तिः कदा भवति? प्रथमं वयं किं कुर्मः? तस्य बीजं स्थापयामः। फलस्य बीजं स्थापयामः। आपणं गत्वा स्वीकृत्य आगच्छति, सः विषयः नास्ति अत्र। भवन्तः वदन्ति फलं कथं प्राप्नोति? पार्श्वे आपणम् अस्ति, ततः आनयामि, सः विषयः नास्ति। मम विषयः कथं फल उत्पत्तिः भवति। प्रथमं तत्र बीजं स्थापयामः, तदनन्तरं तत्र जलादिकं पूरयामः, प्रतिदिनं तस्य रक्षणं कुर्मः, प्रतिदिनं तत्र जलादिकं पश्यामः, स्थापयामः, तस्य कृते आवश्यकरसायनानि स्थापयामः। तत्सर्वं कृत्वा स वृक्षः पूर्णं भवति। तस्मात् ततः फल उत्पत्तिः भवति,
तद् फलं वयं स्वीकुर्मः। तर्हि एवं प्रक्रिया भवति। स्फोटज्ञानम् इति फलम् इति चिन्तयतु। तर्हि तत्रापि एवम् अस्ति, प्रथम उच्चारितध्वनि, तदनन्तर उच्चारितध्वनि, तदनन्तर उच्चारितध्वनि, एवम् अन्तिम उच्चारितध्वनिना सह स्फोटज्ञानं प्राप्नोति। यदा फलं बीजादारभ्य बीजवपनादारभ्य तस्य पूर्णरक्षणं कृत्वा तत्र पुष्पितफलितादिकं भूत्वा ततः यदा फलं प्राप्नोति इव प्रथम उच्चारितध्वनेः आरभ्य अन्तिम उच्चारितध्वनिपर्यन्तं पूर्णक्रियाकलापः तत्र स्फोटज्ञानस्य कारणं भवति। फलस्य प्राप्तौ अपि एवमेव भवति। केवलं प्रथम बीजवपनं कारणं वा, केवलं जलदानं कारणं वा, केवलं जल रसायनस्थापनं कारणं वा न, एतत् सर्वं मिलित्वा फलप्राप्तेः कारणं भवति, हेतुः भवति। एवमेव स्फोटज्ञानस्यापि एवमेव अस्ति। केवलं एक ध्वनि उच्चारणेन अन्तिमध्वनि उच्चारणेन न भवति। आदितः प्रथम उच्चारितध्वनिना आरभ्य अन्तिम उच्चारितध्वनिपर्यन्तं सर्वेषामपि ध्वनीनां सहकारेण स्फोटज्ञानं भवति। स्फोटज्ञानं भवति। तर्हि तत् कथं भवति? एकः ध्वनिः उच्चारितानन्तरं पुनः पुनः ध्वनीनाम् उच्चारणं भवति। तर्हि अनस्यूत प्रवाहेण अन्त्यप्रवृत्तिपर्यन्तं गच्छति। तर्हि तत्र एकस्य प्रयत्नस्य फलम् इति नास्ति, तदेकं पूर्णपरम्परा भवति। तया पूर्णपरम्परायाः फलमस्ति ज्ञानम्। आदितः उच्चारितस्य ध्वनेः आरभ्य अन्तिम उच्चारितध्वनिपर्यन्तं यः प्रयत्नपरम्परा भवति, या यत्नपरम्परा भवति, तस्याः यत्नपरम्परायाः पूर्णं फलमस्ति ज्ञानम्। यदा वयं फलविषये उक्तवन्तः, बीजवपनादारभ्य अन्तिम फल आहरणपर्यन्तं पूर्णप्रक्रिया वस्तुतः फलप्राप्तेः कारणम्। एवमेव आदौ उच्चारितध्वनेः सहायेन अन्तिम उच्चारितध्वनिपर्यन्तं या समूहः, या परम्परा, या प्रयत्नपरम्परा भवति, तस्याः प्रयत्नपरम्परायाः सारः अस्ति अन्तिमं यत् ज्ञानं भवति तत्। अन्तिमं यत् ज्ञानं भवति तत् इत्यर्थः। तर्हि स्फोटाभिव्यञ्जकं नाम केवलं प्रथम उच्चारितध्वनिः इति न, मध्ये उच्चारितः ध्वनिः इति न, अन्तिमम् उच्चारितध्वनिः इत्यपि न। आहत्य सर्वेषामपि ध्वनीनां सारः अस्ति स्फोटाभिव्यञ्जनम् इत्यर्थः। तस्य आशयः स्फोटाभिव्यञ्जकत्वम् आहत्य भवति। स्फोटाभिव्यञ्जकत्वं केवलं एकस्य ध्वनेः इति नास्ति, आहत्य अस्ति। अर्थात् आहत्य ध्वनेः उच्चारणस्य परिणतं रूपं, परिणतं फलमस्ति स्फोटज्ञानं, शब्दज्ञानम् इत्यर्थः। तस्य परिणतं फलं भवति। आहत्य उच्चारितस्य ध्वनेः परिणतं फलमस्ति स्फोटज्ञानम् इत्याशयः तस्य। तदा इदानीं स्पष्टता जाता स्यात्। यदा तर्हि वयम् एकस्मिन् अंशे वयं कर्तुं न शक्नुमः। एकेन अंशेन एकेन ध्वनिना ज्ञानम् अभवत् इति कर्तुं न शक्यते। तथा विवरणं योग्यं नास्ति इति तस्य आशयः। तावदेव एतस्य तावदेव वक्तव्यमस्ति। सामान्यविवरणं जातम् इति मन्ये। तर्हि तत्र पुनरेकवारम् अन्वयं पश्यामः। पूर्वजन्यनादैः सह आहितबीजायाम् आवृत्तपरिपाकायां बुद्धौ अन्त्येन ध्वनिना सह शब्दः अवधार्यते इति तस्य श्लोकस्य
अन्वयः तावदेव वक्तव्यमस्ति। एतावद् विवरणं पर्याप्तमिति मन्ये। एतस्य स्पष्टं जातमिति मन्ये। अग्रे गच्छामः। पठामि। नादैराहितबीजायाम् नादैराहितबीजायाम् अन्तेन ध्वनिना सह अन्तेन ध्वनिना आवृत्तपरिपाकायाम् आवृत्तपरिपाकायाम् बुद्धौ शब्दोऽवधार्यते। बुद्धौ शब्दो अवधार्यते। इदानीं एषः विषयः अत्र समाप्तः। अग्रिमश्लोकः इदानीम् 85तमश्लोकः। ततः आरभ्य 85तमश्लोकादारभ्य कियत्पर्यन्तं 87तमश्लोकपर्यन्तम् 85, 86, 87, 85, 86, 87 इति कारिकात्रयम् वाक्ये पदविषयः, वाक्ये पदानाम् एवं पदे वर्णानां वाक्ये पदं वर्णम् इत्यादीनां प्रतीति कथं भवति इति विषये प्रतिपादयति। वस्तुतः वर्णे वर्णावयवाः भवन्ति, पदे वर्णाः भवन्ति, वाक्ये पदानि भवन्ति। एतत् सर्वं सत्यं वा मिथ्या वा इति विषयः। एतत् सर्वम् अस्ति वा सत्यम् अथवा केवलं भासते वा इति विषयः। कारणं यदा औ इति वर्णः तत्र आ उ इति वर्णावयवौ स्तः। ए इति वयं पश्यामः। अकार इकार इति वर्णावयवौ तत्र स्तः। घटः इति पदं पश्यामः, तत्र वर्णाः भवन्ति। रामः वनं गच्छति इति वाक्यं पश्यामः, तत्र रामः वनं गच्छति इति पदत्रयमस्ति। तर्हि वर्णे वर्णावयवाः, पदे वर्णाः, वाक्ये पदानि च सन्ति। तस्मिन् विषये का धारणा अस्माकं वैयाकरणानाम् इति वाक्यपदीयकारः अग्रिमकारिकात्रयेण तत् प्रतिपादयितुम् आरम्भं करोति। तत्र प्रथमा कारिका अस्ति। पठामः। असतश्चान्तराळेयान् असतश्चान्तरालेयाम् शब्दानस्तीति मन्यते। शब्दानस्तीति मन्यते। प्रतिपत्तुरशक्तिः सा ग्रहणोपाय एव सः। असतश्चान्तराळे यान् शब्दानस्तीति मन्यते। प्रतिपत्तुरशक्तिः सा ग्रहणोपाय एव सः। अस्तु। असतः च अंतराळे यान् शब्दान् अस्ति इति मन्यते। प्रतिपत्तुः अशक्तिः सा ग्रहणोपाय एव इति पदच्छेदः। असतः च अंतराळे यान् शब्दान्
अस्ति इति मन्यते। प्रतिपत्तुः अशक्तिः सा, ग्रहणोपायः एव सः इति तस्य विवरणं। पदच्छेदः। अन्वयं पश्यामः। अन्तराळे, अन्तराळे इति मध्ये इत्यर्थः। कस्य मध्ये, कयोर्मध्ये? अन्तराळम् इत्युक्ते अन्तराळः द्वयोः मध्ये भवति। तर्हि कस्य कस्य मध्ये? ध्वनेः उच्चारणस्य, शब्दस्य शब्दबोधस्य, द्वयोः अन्तराळे मध्ये। अन्तराळे इति मध्ये। कयोः मध्ये? ध्वनेः उच्चारणस्य, शब्दावबोधस्य च मध्ये इत्यर्थः। एतद्द्वयम् अस्ति खलु, ध्वनेः उच्चारणं, शब्दस्य अवबोधः। तन्मध्ये अन्तराळे असतः, असतः इति द्वितीया बहुवचनम्। असतः शब्दान्, वस्तुतः सत् नास्ति, ते शब्दाः असतः शब्दान्। असतः इति द्वितीया बहुवचनम्, असतः इति शब्दान् इत्यस्य विशेषणम्। शब्दान् इत्यस्य कीदृशान् शब्दान्? यान् शब्दान्, कीदृशान् शब्दान्? असतः शब्दान्। अर्थात वस्तुतः ते शब्दाः न सन्ति। अर्थात वर्णस्य ध्वनेः उच्चारणे अनन्तरं शब्दावगमनमध्ये तत्र यान् शब्दान्, कीदृशान् शब्दान्? असतः शब्दान्। विशेषणविशेषमस्ति। असतः इति तस्य सद्भावः नास्ति इत्युक्ते स नास्ति एव, तस्य सत्त्वं नास्ति। तत्र के भवन्ति? तत्र वाक्ये पदानि भवन्ति, पदे वर्णाः भवन्ति, वर्णे वर्णावयवाः भवन्ति। एते सर्वे असतः, एते सर्वे असत्। एतत् सर्वं नास्ति, एतत् सर्वं केवलं भावना अस्ति। तदेव आचार्यः वदति अन्तराळे असतः यान् शब्दान् अस्ति इति मन्यते। अस्ति इति मन्यते। एते सर्वे शब्दाः वर्णे वर्णे वर्णावयवाः, पदे वर्णाः, वाक्ये पदानि, एतत् सर्वम् असत्सु सन्ति इति बोधः भवति केवलम्। अर्थात् न सन्ति, तथापि किं भवति? अस्ति इति मन्यते। अस्ति इति वयं धारणां कुर्मः। वयम् अस्माकं धारणा अस्ति, एतदस्ति इति अस्माकं धारणा। सा धारणा प्रतिपत्तुः अशक्तिः अस्ति। प्रतिपत्तुः अशक्तिः अस्ति। प्रतिपत्ता नाम यः शब्द अर्थावगमनस्य प्रयत्नं करोति सः प्रतिपत्ता। तस्य असामर्थ्यं, तद् तस्य अशक्तिः अस्ति। सः यदि एवं चिन्तयति चेत् एतत् सर्वं सत्यमस्ति इति यदि सः चिन्तयति चेत् तद् तस्य सा धारणा प्रतिपत्तुः अशक्तिः भवति। प्रतिपत्तुः अशक्तिः भवति। प्रतिपत्ता नाम यः शब्दावगमनं करोति सः प्रतिपत्ता। यः शब्दावगमनं करोति सः प्रतिपत्ता। तस्य अशक्तिः अस्ति, तस्य अशक्तिः अस्ति। तथापि वाक्ये दृश्यमाना, तदस्माभिः योजनीयं। तत्र एकवाक्यं योजनीयम् अन्वयनिमित्तं। तथापि वाक्ये दृश्यमाना ते, तथापि वाक्ये दृश्यमाना ते, ते नाम वर्णपद वर्णावयवाः ते सर्वे ग्रहणोपाय एव। स ग्रहणोपाय एव। वस्तुतः ग्रहणस्य किमस्ति? स्फोटग्रहणाय केवलं सहायकाः भवन्ति। वर्णावयवाः, वर्णाः, पदानि, एतत् सर्वं स्फोटग्रहणाय केवलं सहायकाः भवन्ति। स्फोटे एतत् किमपि नास्ति। स्फोटग्रहणाय सहायकाः भवन्ति। वस्तुतः स्फोटे वर्णः नास्ति, वर्णावयवः नास्ति, पदं नास्ति। तत्सर्वम् उपायः,
तत्सर्वं ग्रहणोपायः। परन्तु वयं चिन्तयामः यान् शब्दान् अस्ति इति मन्यते, वस्तुतः असतः असतः यान् शब्दान् अस्ति इति मन्यते तत्तु प्रतिपत्तुः अशक्ति, असामर्थ्यम्, अन्यत् किमपि नास्ति। वस्तुतः तथा नास्ति, परन्तु दृश्यते, श्रूयते, तर्हि तत् ते ग्रहणोपायाः, ते ग्रहणोपायाः, ते वस्तुतः स्फोटग्रहणस्य उपायाः। वर्णं, पदं, वाक्यम् एतेषाम् अभिव्यञ्जकध्वनयः परस्परभिन्नाः भवन्ति। तर्हि प्रथमं वयम् उक्तवन्तः, प्रथमम् उच्चारितैः ध्वनिभिः अथवा तेषां ध्वनीनां सहायेन अन्तिमध्वनिना तत्र अभिव्यञ्जनं भवति इति वदति। परन्तु तत्र वर्णेन विना पदं नास्ति, पदेन विना वाक्यं नास्ति इति भवन्तः चिन्तयन्ति चेत् तद् वस्तुतः असामर्थ्यं। वर्णेन विना पदं नास्ति, पदेन विना वाक्यं नास्ति इति तद् यदि यः कोऽपि चिन्तयति तद् तस्य असामर्थ्यम् अस्ति, अज्ञानमस्ति, तद् वस्तुतः सत्यं नास्ति। तत् केवलं वाक्यस्य अवगमनाय, अर्थस्य अवगमनाय उपायाः भवन्ति एते सर्वे। अर्थात् वस्तुतः स्फोटः अक्रमः अभिन्नः, तस्य कोऽपि क्रमः नास्ति, अक्रमः अस्ति, स्फोटः अभिन्नः अस्ति। तर्हि तस्य ग्रहणकाले केवलं भिन्नता सक्रमः भवति, तस्य न भवति, तत् केवलं ग्रहणोपायः। तत्र केवलम् अभिव्यञ्जकध्वनौ, शब्दस्य अभिव्यञ्जकः ध्वनयः, शब्दस्य अभिव्यञ्जकध्वनौ किं भवति? क्रमः भवति, भेदः भवति, वर्णं, पदं, वाक्यम् इत्यादि सर्वं भवति। कुत्र? ध्वनौ। तत्तु कुत्र नास्ति? स्फोटे नास्ति, शब्दे नास्ति। शब्दे न वर्णः, न वर्णावयवः, न पदं, न वाक्यं, किमपि नास्ति, सः अक्रमः। अर्थात् अखण्ड स्फोटग्रहण उपायाः एते सर्वे। वस्तुतः सत्यं नाम अखण्डस्फोटः अस्ति, अखण्डस्फोटः इति अस्ति। तस्य अखण्डस्फोटस्य ग्रहण उपायाः एते भवन्ति। ज्ञानमिति एकमेव अस्ति, तत्र केवलं तर्हि सः एकः एव अस्ति ज्ञानं, तस्य केवलं अन्य सर्वं मिथ्याभूताः सन्ति इति आचार्यस्य मतं। तदेव तत्र अन्वयक्रमं वयम् एकवारं पुनः पश्यामः। अन्तराळे ध्वनेः उच्चारणस्य शब्दस्य अवबोधस्य च मध्ये अन्तराळे असतः यान् शब्दान्, ये शब्दाः न सन्ति परन्तु तान् शब्दान्, वर्णेषु अवयवः, वर्णः, पदं, वाक्यम् इत्यादि ये शब्दाः तान् अस्ति इति मन्यते, ते सर्वे सत्यमस्ति इति मन्यते। साधारणा प्रतिपत्तुः अशक्तिः भवति। साधारणा प्रतिपत्तुः अशक्तिः अस्ति अथवा असामर्थ्यमस्ति। यः अवगच्छति सः प्रतिपत्ता नाम बोधा, प्रतिपत्ता नाम बोधा, बोद्धुः असामर्थ्यमस्ति। तथापि वाक्ये दृश्यमाना सा, तथापि वाक्ये दृश्यमानाः ते इत्युक्ते तथापि वाक्ये दृश्यमानाः, तथापि वाक्ये दृश्यमानाः ते वर्ण, पद, पदावयव इत्यादि। ते इत्युक्ते ते सर्वे, इत्युक्ते वाक्ये ये वर्णाः भवन्ति, पदानि भवन्ति, तानि सर्वाणि किमस्ति? तर्हि तत् ग्रहणोपाय एव।
ग्रहण उपाय एव इति उक्तम्। ग्रहण शब्दग्रहणस्य स्फोटग्रहणस्य उपायः भवति, स्फोटग्रहणस्य उपायः भवति इत्यर्थः इति तस्य आशयः। तावदेव तस्मिन् विषये वक्तव्यम्। एकवारं वयं पठामः, अवगतमिति मन्ये। तर्हि एतत् सर्वम् असत्यं, मिथ्या। वर्णावयवः, वर्णः, पदम् इत्यादि एतत् सर्वम् अखण्डस्फोटग्रहणाय उपायः, अखण्डस्फोटग्रहणाय उपायः भवति। इतोपि तस्य विषये अग्रे विवरणं भवति, तद् वयम् अग्रिमवर्गे वयं पश्यामः। पठामः। असतश्चान्तरालेयान् असतश्चान्तरालेयाम् शब्दानस्तीति मन्यते। शब्दानस्तीति मन्यते। प्रतिपत्तुरशक्तिः सा प्रतिपत्तुरशक्तिः सा ग्रहणोपाय एव सः। ग्रहणोपाय एव सः। एतावदेव अद्य वयं